पूर्वपीठिकां संरचयामि। कारकं कारकं नाम क्रियाजनकम्। तर्हि अनेन सिद्धं यत् क्रिया सर्वदा जन्या, क्रिया सर्वदा उत्पाद्या भवति। तर्हि क्रिया उत्पाद्या चेत् जन्या चेत् जनकः कः इति प्रश्ने, यथा घटस्य जनकः मृत् वर्तते, न केवलं मृत्, मृदपि चक्रमपि दण्डोपि कुलालोपि, एते एतानि कारणानि अर्थात् कारणसामग्री, कारणकूटौ कारणसामग्री शब्दः वर्तते। तर्हि तर्हि कारण कूटौ कारणसामग्री वर्तते। तर्हि क्रियायाः जनकं कारणं किमिति चेत् तानि षट् कारकानि, कर्तृ कर्म करण संप्रदान अपादान अधिकरणानि यानि षट् कारकानि सन्ति, एतैः सर्वैरपि कारकैः मिलित्वा सम्भूय क्रियायाः निष्पत्तिः उत्पत्तिश्च क्रियते। इत्थं क्रिया एतैः कारकैः क्रियायाः उत्पत्तिर्भवति इति आगतम्। तर्हि तत्र कर्मकारकं कर्तृकारकं नाम व्यापाराश्रयः, कर्मकारकं नाम फलाश्रयः, कर्तृवृत्ति व्यापारजन्य फलस्य आश्रयो भवति यः तत् कर्मकारकम् इत्युच्यते। अत्यन्तं सरलम् उदाहरणं, रामः तण्डुलं पचति। पच् धातोः विक्लित्यनुकूल व्यापारः इत्यर्थः। तिङ् प्रत्ययस्य आश्रयः कर्ता अर्थः। विक्लित्यनुकूल व्यापारस्य आश्रयः रामः, अतः रामस्य शरीरस्य विग्रहस्य शरीरस्य तस्य देहस्य रामसम्यकस्य देहस्य कर्ता इति संज्ञा भवति। कर्तृसम्यकात् रामपदात् रामशब्दात् राम इति प्रातिपदिकात् प्रथमा विभक्ति रामः इति। विक्लित्यनुकूल व्यापारजन्यं यत् फलं विक्लित्तिः, सा च विक्लित्तिः तण्डुले वर्तते। अतः कर्तृवृत्ति व्यापारजन्य फलाश्रयः तण्डुलः, अतः तण्डुलस्य कर्मसंज्ञा। कर्मसंज्ञा तावत् तण्डुलस्य धान्यस्य पुरतः अस्माकं द्रव्यविशेष पुरतः यः पदार्थः उपस्थितः धान्यविशेषः तण्डुलः, तस्य द्रव्यस्य कर्म इति संज्ञा। अं विभक्तिस्तावत् तद्बोधकात् तण्डुलशब्दात् भवति। तर्हि अयं भेदः अत्र अवगन्तव्यः। विभक्तयः तावत् शब्दात् भवन्ति, कर्तृकर्मादि संज्ञाः अर्थस्य भवन्ति इति भेदः अवगन्तव्यः अत्र। तर्हि उदाहरणं, रामः तण्डुलं पचति इति सिद्धम्। अस्यैव वयं कर्मणि प्रयोगं यदा स्वीकुर्मः, रामेण तण्डुलः पच्यते इति प्रयोगः दृश्यते। अत्रापि पच धातोः प्रयोगो वर्तते, तस्य विक्लित्यनुकूल व्यापारः इत्येव अर्थः। अत्रापि राम एव कर्ता, तण्डुल एव कर्म, परन्तु विभक्तिः भिन्ना, यत् पचति इत्यत्र दृश्यते। रामः तण्डुलं पचति इति वाक्ये रामप्रातिपदिकाद् या विभक्तिः, तण्डुलप्रातिपदिकाद् या विभक्तिः, तद्भिन्ना एव विभक्तिः कर्मणि प्रयोगे दृश्यते। रामेण तण्डुलः पच्यते, अथवा विपरीतमपि वदामः, रामेण तण्डुलः पच्यते इति कर्मणि प्रयोगे या विभक्तिः दृश्यते, सा विभक्तिः कर्तरि प्रयोगे न दृश्यते। अत्र किं कारणम्? अस्य भेदस्य कारणं किम् इति प्रश्ने तत्र एकं सूत्रं मुख्यरूपेण वर्तते, अनभिहिते इति। अनभिहिते इति इदम् अधिकारसूत्रं। तच्च सूत्रं विभक्तिविधायकैः सूत्रैः सह सम्बध्यते। अनभिहिते इत्येतदनन्तरं विभक्तिविधायकानि सूत्राणि सन्ति। कर्मणि द्वितीया,
कर्तृकरणयोस्तृतीया, चतुर्थी संप्रदाने, अपादाने पंचमी, षष्ठी शेषे, सप्तम्यधिकरणे च इत्येवम्। तर्हि एतैः प्रत्येकैः सूत्रैः अनभिहिते इत्यस्य पदस्य संबंधो वर्तते। अनभिहिते कर्मणि द्वितीया, अनभिहितयोः कर्तृकरणयोः तृतीया, अनभिहिते संप्रदाने चतुर्थी, अनभिहिते अपादाने पंचमी इत्येवं रीत्या। तर्हि अभिहितं न अभिहितं अनभिहितं तस्मिन् अनभिहिते इत्यत्र तत्र नै तत्पुरुष समासो वर्तते। अभिहितं नाम उक्तम्, अनभिहितं नाम अनुक्तम् इत्यर्थः। अनुक्ते सति कर्मणि द्वितीया, अनुक्ते कर्तरि तृतीया, अनुक्ते करणे तृतीया, अनुक्ते संप्रदाने चतुर्थी, अनुक्ते अपादाने पंचमी इत्येवं रीत्या एतेषां सूत्राणाम् अर्थो भवति। तर्हि प्रश्नः उदेति, केन अनुक्ते सति अथवा केन उक्ते सति इति। तत्र अपरम् एकं वार्तिकम् अस्य उपकारकत्वेन वर्तते। अभिधानञ्च प्रायेण तिङ्कृत्तद्धितसमासैः इति। तिङ् प्रत्ययेन वा कृत् प्रत्ययेन वा तद्धित प्रत्ययेन वा समासेन वा यदा कर्मकारकम् अनुक्तं भवति तदा द्वितीया विभक्तिः कर्तव्या। तर्हि कर्मणि द्वितीया इत्यस्य अनुक्ते कर्मणि द्वितीया, अनुक्ते इति पदं संबद्धं। तत्र एकं सूत्रम् उदाहरणत्वेन स्वीकृत्य पश्यामः। अनुक्ते कर्मणि द्वितीया इत्यर्थो लभ्यते। केन अनुक्ते? तिङ् प्रत्ययेन वा कृत् प्रत्ययेन वा तद्धितेन वा समासेन वा यदा कर्मकारकम् अनुक्तम् अनभिहितं भवति तदा द्वितीया विभक्तिः कार्या। तर्हि देवदत्तः एतदग्रेपि पश्यामः। कर्तृकरणयोस्तृतीया इत्यत्रापि तथैव पश्यामः। अनुक्ते कर्तरि यदा कर्तृकारकम् अनुक्तं भवति केन? तिङ् प्रत्ययेन वा कृत् प्रत्ययेन वा तद्धित प्रत्ययेन वा समासेन वा यदा कर्तृकारकं कर्ता अनुक्तः भवति तदा तृतीया विभक्तिः कर्तव्या। तर्हि उक्तं चेत् का विभक्तिः स्यात्? तदानीं वार्तिककृता वार्तिकमुक्तम् अभिहिते तु प्रथमा। यदा कारकम् एतैः चतुर्भिः अन्यतमैः यदा अभिहितं भवति, तिङा वा कृता वा तद्धितेन वा समासेन वा यदा कारकम् अभिहितं भवति यत्किंचित् कारकं, तदानीं तावत् प्रथमा एव भवति, न तु तत्तत् सूत्रैः विहिताः तत्तद् विभक्तयः। उदाहरणं किमासीत्? रामः तण्डुलं पचति इत्युदाहरणमासीत्। पचति इत्यत्र तिङ् प्रत्ययः वर्तते। अनेन तिङ् प्रत्ययेन कर्ता उक्तः वर्तते, अत एव अयं कर्तरि प्रयोगः इति कथ्यते। तर्हि कर्ता उक्तः कर्म अनुक्तो वर्तते। तर्हि कर्ता उक्तः इति कारणात् कर्तृबोधकात् प्रातिपदिकात् प्रथमा विभक्ति आगता रामः। कर्मकारकम् अनुक्तं वर्तते, अतः कर्मबोधकात् प्रातिपदिकात् द्वितीया आगता तण्डुलं। रामः तण्डुलं पचति इति प्रयोगः सिद्धः। कर्मणि प्रयोगे स्वीकुर्मश्चेत् पच्यते, तत्रापि तिङ् वर्तते, परन्तु तत्र तिङ् प्रत्ययस्य कर्ता अर्थो न अपितु कर्म अर्थः। तत्र तिङ् प्रत्ययस्य पच्यते इत्यत्र तिङ् प्रत्ययस्य कर्मकारकम् अर्थः। तर्हि तिङा कर्मकारकम् उक्तं, कर्तृकारकं नोक्तं वर्तते। अतः कर्तृकारकस्य अनुक्तत्वात् कर्तृबोधकात् प्रातिपदिकात् अनभिहिते कर्तरि तृतीया इत्यनेन तृतीया आगता रामेण। कर्मकारकम् उक्तं वर्तते, अतः कर्मबोधकात् प्रातिपदिकात् प्रथमा आगता अभिहिते तु प्रथमा इत्यनेन। श्रीरामेण तण्डुलः पच्यते इति कर्तरि प्रयोगे कर्मणि प्रयोगे च यद्यपि क्रिया एका एव, व्यापारः एक एव, विकृत्यनुकूल व्यापार एव,
कर्तापि राम एव कर्मोऽपि तण्डुल एव तत्र नास्ति वैलक्षण्यं तथापि विभक्ति प्रयोगे वैलक्षण्यम् आगतम् तत्र पृष्ठभूमौ सूत्रं वर्तते अनभिहिते इति। अस्तु एतावता एतादृशस्य भेदस्य कारणं किम् इत्यवगतम्। परन्तु विवक्षितः विषयः तु अयं नास्ति। इदानीं मदुक्ते उदाहरणे एका एव क्रिया प्रयुक्ता वर्तते। रामः तण्डुलं पचति इति वा भवतु, रामेण तण्डुलः पच्यते इत्यत्र वा पच् धातुः एक एव प्रयुक्तः। यत्र धातुद्वयप्रयोगः तत्र अर्थात् धातुद्वयं चेत् क्रियाद्वयमस्ति, तर्हि यत्र क्रियाद्वयप्रतीतिः तत्र कथं भवन्ति, कथा व्यवस्था कथं स्यात्, किम् उभय इदानीं तयोः व्यापारयोः कर्तापि एक एव कर्मापि एक एव चेत् तत्र कथं व्यवस्था स्यात् इति धातुद्वयप्रयोगस्थले कीदृशी व्यवस्था इत्यमुं विषयं स्वीकृत्य अत्र किञ्चित् अहं प्रतिपादयामि। एतत् सन्दर्भे अधुना चत्वारि भिन्नानि भिन्नानि उदाहरणानि कथयामि यत्र भवन्तः अवश्यं धातुद्वयम् अर्थात् व्यापारद्वयं वर्तते इति ज्ञातुं प्रभवन्ति। कुत्र तत्र प्रथमम् उदाहरणम् इदं पक्वम् ओदनं खादति अथवा पक्वः ओदनः खाद्यते। एतद् वाक्यद्वयमपि प्रथमोदाहरणे भवितुमर्हति। किमिति पक्वः ओदनः खाद्यते अथवा पक्वम् ओदनं खादति इति एतद् वाक्यद्वयमपि प्रथमोदाहरणे भवति। तर्हि अत्र भवन्तः पश्यन्ति खाद् धातुः अपि प्रयुक्तः, पच् धातुः अपि प्रयुक्तः। अस्तु द्वितीयम् उदाहरणं किमस्ति? ओदनं पक्त्वा भुङ्क्ते अथवा ओदनः पक्त्वा भुज्यते। अर्थात् उभयोः अत्र कर्तरि प्रयोगे कर्मणि प्रयोगे च वाक्यद्वयम् उच्यते मया अत्र। ओदनं पक्त्वा भुङ्क्ते अथवा ओदनः पक्त्वा भुज्यते इति इदं द्वितीयम् उदाहरणम्। तृतीयं तावत् रामः ग्रामं गन्तुम् इच्छति। द्वितीय उदाहरणेपि वयं धातुद्वयं व्यापारद्वयं वर्तते इति ज्ञातुं शक्नुमः। पक्त्वा ओदनं पक्त्वा भुङ्क्ते इत्यत्रापि पच् धातुः भुज् धातुः वर्तते। पुनः तृतीयम् उदाहरणं किमस्ति? रामः ग्रामं गन्तुम् इच्छति। तत्रापि व्यापारद्वयं गमनव्यापारः इच्छाव्यापारश्च इच्छानुकूलव्यापारश्च। इदं तृतीयम् उदाहरणं। चतुर्थम् उदाहरणं देवदत्त ओदनं भुक्त्वा ग्रामं गच्छति इति चतुर्थम् उदाहरणम्। अत्रापि क्रियाद्वयं भुज धातुः व्यापारद्वयं भोजनव्यापारः गमनव्यापारश्च। एवं रीत्या चत्वारि उदाहरणानि सन्ति। चतुर्षु स्थलेषु अपि किञ्चित् व्यवस्था ईषदीषद् भिन्ना भिन्ना वर्तते। पश्यामः। प्रथमम् उदाहरणं किम् उक्तवान्? पक्वम् ओदनं खादति इति कर्तरिप्रयोगे वा पक्वः ओदनः खाद्यते इति कर्मणि प्रयोगे वा उदाहरणम्। अत्र पश्यन्तु कर्तरिप्रयोगं स्वीकुर्मः। खादति, कः खादति? रामः खादति। किं खादति सः? ओदनं खादति। सः ओदनः कीदृशः? पक्वः वर्तते। तर्हि अत्र पच् धातोः निष्ठाप्रत्ययकृतः तप् प्रत्ययः। निष्ठातकारस्य वकारादेशो भवति पचोवः इति सूत्रेण पक्व शब्दः निष्पन्नः। निष्ठातकारः कस्मिन् अर्थे भवति? कर्मार्थे, भूते कर्मणि तप् प्रत्ययः। तर्हि विक्लित्याश्रयः पक्वशब्दस्य विक्लित्याश्रयः विक्लित्तिरूपफलाश्रयः। विक्लित्याश्रयः कः? अर्थात् यथा वयं रामः तण्डुलं पचति इत्यत्र पच् धातोः विक्लित्यनुकूलव्यापारः अर्थः इति वदामः। विक्लित्तिरूपं फलं कुत्र जायते? तण्डुले। अतः तण्डुलः विक्लित्याश्रयः फलाश्रयः। तद्वत् पक्वा शब्दस्य विक्लित्याश्रयः इत्यर्थः। विक्लित्याश्रयः कः? ओदनपदार्थः। तर्हि पक्वः इत्यत्र निष्ठाक्तप्रत्ययेन कृत्प्रत्ययेन कर्मकारकम् अभिहितं वर्तते। खादति इत्यत्र तिप्रत्ययेन कर्ता अभिहितो वर्तते।
इदानीं समस्या का आगता, ओदने भोजन खादन धातु निरूपित कर्मत्व शक्तिरपि वर्तते, विक्लित्यनुकूल व्यापार निरूपित कर्मत्व शक्तिरपि ओदने वर्तते। अर्थात ओदनः विक्लित्यनुकूल व्यापारं प्रत्यपि कर्मकारकं, खादन व्यापारं प्रत्यपि कर्मकारकं। तत्रापि खादति इत्यत्र तिप्रत्ययेन कर्ता उक्तः कर्मकारकम् अनुक्तम्, पक्वः इत्यत्र कर्म उक्तं कर्ता अनुक्तः। तर्हि ओदनस्य कर्मकारकस्य खादति इत्यत्र तिङन्तेन अनुक्त कर्मकारकम् अनुक्तम्, ओदनगत कर्मत्व शक्तिः खादति इति तिङन्तेन अनुक्ता, विक्लित्यनुकूल व्यापार निरूपिता कर्मत्व शक्तिः ओदने वर्तमाना उक्ता वर्तते। तर्हि इदानीम् ओदनं यत् कर्मकारकम् अभिहितम् अपि वर्तते, अनभिहितमपि वर्तते, उभयं जातमिदम्। इदानीं पूर्वेषु उदाहरणेषु रामः तण्डुलं पचति इत्यत्र स्पष्टमासीत्, तण्डुलाख्यं कर्मकारकम् अनुक्तमेव, तिङा अनुक्तं वर्तते इति। परन्तु प्रकृतम् यद् उदाहृतं तत्र ओदनः यत् कर्मकारकं खादति इति तिङन्तेन अनुक्तं, पक्व इति कृदन्तेन तत्रापि कृत्प्रत्ययेन उक्तं वर्तते। तर्हि कर्मकारकस्य एकेन उक्तत्वात् अपरेण अनुक्तत्वात् किमत्र अनभिहिते कर्मणि द्वितीया इति द्वितीया विभक्ति कर्तव्या वा, उत अभिहिते तु प्रथमा इति प्रथमा विभक्तिः कर्तव्या वा इति संशयः आपद्यते। तर्हि का व्यवस्था कर्तव्या अत्र? तर्हि अत्र एतादृशी व्यवस्था शास्त्रकृद्भिः निर्णीता वर्तते। किमिति चेत् अत्र क्रियाद्वयं व्यापारद्वयं, एकः व्यापारः प्रधानीभूतः व्यापारः, अपरः व्यापारः अप्रधानीभूतः व्यापारः। कः प्रधानीभूतः व्यापारः, कः अप्रधानीभूतः व्यापारः, एतद्वयं कथं जानीमः? तदानीम् उच्यते तिङन्तेन उपस्थाप्यमानः व्यापारः प्रधानीभूतः। साध्यरूपा क्रिया, साध्यरूपः व्यापारः प्रधानो भवति, सिद्धरूपव्यापारः अप्रधानो भवति इति। तर्हि कृदन्तोपस्थाप्यमाना क्रिया अप्रधाना, तिङन्तोपस्थाप्यमाना क्रिया प्रधाना। तर्हि खादति पक्व ओदन खादति, एवं स्थितिरस्ति। तर्हि पक्व इति कृदन्तः शब्दः, खादति इति तिङन्तः शब्दः। तर्हि खादति इति शब्देन तिङन्तेन बोध्यमानः व्यापारः खादनानुकूलव्यापारः, सः प्रधानः जातः। पक्व इति कृदन्तेन बोध्यमानः विक्लित्यनुकूलव्यापारजन्य विक्लित्याश्रयः इति तत्र पक्व इति कृदन्ते वर्तमानो यो पच धातुः तेन बोध्यमानः व्यापारः अप्रधानीभूतः व्यापारः। एवं स्थितौ प्रधानभूत व्यापार निरूपित कर्म, प्रधान व्यापार निरूपिता कारक शक्तिरेव ग्राह्या, अप्रधान व्यापार निरूपिता कारक शक्तिः न ग्राह्या। अप्रधान व्यापारः प्रधान व्यापारम् अनुसरति इत्युक्तम्। अर्थात् प्रधान व्यापारेण व्यापार निरूपिता कर्मत्व शक्तिरेव तिङ्कृत् तद्धित समासैः उक्ता वा अनुक्ता वा इति द्रष्टव्यम्। ता नियमः कः? अनभिहिते कर्मणि द्वितीया इत्यस्य नियमस्य इतोपि विस्तारः जातः। प्रधान व्यापार निरूपिता कारक शक्तिरेव यदा तिङ्कृत् तद्धित समासैः अभिहिता तदानीं प्रथमा, प्रधान क्रिया निरूपिता कारक शक्तिः यदा अनिभिहिता तदानीं सा विभक्तिः इति प्रधान क्रियामनुसृत्यैव द्रष्टव्यम् इति। तर्हि खादति इति तिङन्तेन प्रतिपाद्यमानः यः प्रधानीभूत व्यापारः
तन्निरूपिता या कर्मत्वशक्तिः ओदने वर्तते सा अनुक्ता। अतः तदनुसारेणैव अत्र द्वितीया विभक्तिर्भवति। अतः तद्विशेषणत्वात् पक्वशब्दादपि द्वितीया विभक्तिः पक्वम् ओदनं खादति इति प्रयोगः निष्पद्यते। अतएव अत्र यदा इदानीं पक्वः ओदनः, इदानीं तात्पर्यं किं, विक्लित्यनुकूलव्यापार विक्लित्याश्रयत्वात् विक्लित्यनुकूलव्यापारनिरूपिता कर्मत्वशक्तिः या ओदने वर्तते सा पक्वः इत्यत्र कृत्प्रत्ययेन अभिहिता चेदपि अत्र प्रथमा विभक्तिः न कार्या। प्रधानक्रियानिरूपिता या कर्मत्वशक्तिः सा तिङन्तेन अनभिहिता, तिङा अनभिहिता इति कारणात् द्वितीया विभक्तिरेव कार्या। तर्हि अप्रधानभूतव्यापारः प्रधानभूतव्यापारम् अनुसरति इति तात्पर्यम् आगतम्। एतादृशी व्यवस्था कृता। अतएव पक्वः ओदनः खाद्यते इत्यत्र, खाद्यते इति कर्मणि प्रयोगः, तत्र प्रधानक्रियानिरूपिता कर्मत्वशक्तिः ओदनवृत्तिः या वर्तते सा उक्ता वर्तते। खाद्यते इत्यत्र तिङन्तेन तिङन्तघटिततिङा कर्मकारकम् अभिहितम्। अतः कर्मबोधकात् प्रातिपदिकात् तण्डुलपदा ओदनपदात् प्रथमा विभक्तिरेव। अतः पक्वः ओदनः खाद्यते इति। एतदा द्वितीयम् उदाहरणं स्वीकुर्मः, तदानीम् इतोपि स्पष्टं भवति। ओदनः पक्त्वा भुज्यते इति। तर्हि अत्र पक्त्वा ओदनः पक्त्वा, ओदनं पक्त्वा भुङ्क्ते अथवा ओदनं पक्त्वा खादति, ओदनः पक्त्वा भुज्यते इति। तर्हि अत्र पश्यन्तु, अत्रापि खादनानुकूलव्यापारः प्रधानीभूतव्यापारः तिङन्तोपस्थाप्यमानत्वात्। पक्त्वा इति कृदन्तः, पच् धातोः त्वा प्रत्यय क्रियते, पक्त्वा इति रूपं सिद्धम्। तर्हि अत्रापि व्यापारद्वयं, विक्लित्यनुकूलव्यापारः खादनानुकूलव्यापारश्च। तर्हि विक्लित्यनुकूलव्यापारनिरूपिता कर्मत्वशक्तिः ओदने अनुक्ता वर्तते। इदानीम् ओदनः पक्त्वा भुज्यते इत्युच्यते। तर्हि भुज्यते इत्यत्र तिङन्तोपस्थाप्यमानः व्यापारः यः भोजनानुकूलव्यापारः तन्निरूपिता या कर्मत्वशक्तिः ओदने वर्तते सा उक्ता वर्तते। भुज्यते इति कर्मणि प्रयोगः, तत्र तिङा कर्मकारकम् अभिहितम्। तर्हि प्रधानक्रियानिरूपिता कर्मत्वशक्तिः या ओदने अस्ति सा अभिहिता। अप्रधानक्रियानिरूपिता ओदनशक्तिः या ओदने वर्तते सा अनभिहिता वर्तते। तर्हि अत्रापि प्रथमा विभक्तिः कार्या वा द्वितीया विभक्तिः कार्या वा इति संशयः पूर्वोक्तवदेव आगतः। तर्हि क्रियानुरोधिनी एव अत्र द्रष्टव्या। तर्हि प्रधानक्रियानिरूपिता कर्मत्वशक्तिः अभिहिता इति कारणात् तत्र प्रथमा एव भवति। तर्हि ओदनः पक्त्वा भुज्यते। यदि प्रधानक्रियानिरूपिता कर्मत्वशक्तिः अनुक्ता एव स्यात् तदानीं द्वितीया भवितुमर्हति। ओदनं पक्त्वा भुङ्क्ते, ओदनं पक्त्वा खादति, ओदनः पक्त्वा खाद्यते इत्येवं रीत्या अत्र व्यवस्था आयाति। अस्तु, तर्हि तात्पर्यं किमागतं? प्रधानक्रियाम् अनुसृत्यैव विभक्तीनां प्रवृत्तिः अर्थात् प्रधानक्रियानिरूपिता कारकशक्तिः अभिहिता वा अनभिहिता वा इति विषयं ज्ञात्वा तदनुसारेण विभक्तिः कार्या इति एवं रीत्या व्यवस्था लब्धा। इयं च व्यवस्था कीदृशस्थले? यदा भिन्न भिन्न व्यापार निरूपिता कारकशक्तिः एकस्मिन्नेव द्रव्ये आयाति तदानीमेव अयं क्लेशः। भिन्न भिन्न क्रिया निरूपिता कारकशक्तिः भिन्न भिन्न द्रव्ये भवति चेत् एतादृश व्यवस्था नास्ति तत्र। यथा ओदनं भुक्त्वा ग्रामं गच्छति देवदत्तः, रामः ओदनं भुक्त्वा ग्रामं गच्छति। अत्रापि क्रियाद्वयं, गमनव्यापारः भोजनव्यापारः। भोजनव्यापारनिरूपित कर्मत्वशक्तिः ओदने वर्तते, गमनव्यापारनिरूपित कर्मत्वशक्तिः ग्रामे वर्तते।
तर्हि पूर्वोक्तोदाहरणात् उदाहरणाभ्याम् इदम् उदाहरणं भिन्नं। पूर्वत्र व्यापारद्वयं व्यापारद्वयनिरूपितकर्मत्वशक्तिः एकस्मिन्नेव ओदने आगतं द्रव्ये, परन्तु अत्र व्यापारद्वयं तद्व्यापारद्वयनिरूपितकर्मत्वशक्तिः भिन्नभिन्नद्रव्ये। तर्हि पूर्वोक्ता व्यवस्था कीदृशस्थले इति ग्राह्यम्, अर्थात् प्रधानानुरोधिन्येव विभक्तीनां प्रधानव्यापारानुरोधिन्येव विभक्तीनां प्रवृत्तिः इत्ययं व्यवस्था एकद्रव्ये भिन्नक्रिया निरूपितकारकशक्तेः प्रवृत्तौ इत्येवं व्यवस्थायाः सिद्धिर्भवति। इदं तृतीयम् उदाहरणं वर्तते। चतुर्थम् उदाहरणं यद्दत्तं, समयः अस्ति वा, वक्तुं शक्यते? रामः ग्रामं गन्तुम् इच्छति। अत्रापि कर्ता व्यापारद्वयम्, उभयोरपि व्यापारयोः कर्ता एक एव, रामः। राम एव गन्तुम् इच्छति, गमनमपि रामः करोति, इच्छामपि राम एव करोति। इच्छानुकूलव्यापारोऽपि रामे वर्तते, गमनानुकूलव्यापारोऽपि रामे वर्तते। ग्रामं गन्तुम् इच्छति। तर्हि इदानीं गन्तुम् इत्यत्र व्यापारद्वयं गम् धातुः इच्छ धातुः। तर्हि अत्र उभाभ्यामपि धातुभ्यां व्यापारद्वयनिरूपित गमनव्यापारः इच्छानुकूलव्यापारः, एतद् व्यापारद्वयनिरूपितकर्मत्वं यद् कर्मत्वशक्तिः या ग्रामे वर्तते सा अनुक्ता एव। उभयमपि इदानीम् अत्र क्लेशः नास्ति, उभयनिरूपितकर्मत्वशक्तिरपि अनुक्ता। उभयस्मिन् व्यापारे ग्रामः कर्मकारकम्, ग्रामं गन्तुम् इच्छति सः। तर्हि अत्र इच्छति इत्यत्र ग्रामस्याप्यन्वयः गमनस्याप्यन्वयः। गमनं कर्तुम् इच्छति, कुत्र गमनं कर्तुम् इच्छति? ग्रामं गन्तुम् इच्छति। तर्हि इच्छायां ग्रामोऽपि विषयः, गमनमपि विषयः। तर्हि इच्छानिरूपितकर्मत्वशक्तिः गमनेऽपि वर्तते, ग्रामेऽपि वर्तते, परन्तु गन्तुम् इति कृदन्तम् अव्ययसम्यकं च अव्ययादुत्पन्नायाः द्वितीयायाः लुक् भवति, तत्र विभक्तिः न श्रूयते। उत्पत्तौ अपि ग्रामशब्दात् अम् विभक्तिर्भवति, ग्रामम् इति प्रयोगः। गमनव्यापारं प्रति ग्रामः कर्म तदपि अनुक्तं वर्तते। तर्हि व्यापारद्वयनिरूपितकर्मत्वं ग्रामवृत्तिकर्मत्वम् उक्तमेव वर्तते, अनुक्तमेव वर्तते, अतः तत्र द्वितीया प्रवर्तते इति। अतः अत्र प्रधानक्रियया अनुक्तं चेदपि अप्रधानक्रिया अनुक्तं चेदपि तस्य बाधकत्वम् अत्र किमपि नास्ति द्वितीया प्रवृत्तौ। अर्थात् गन्तुम् इति कृदन्तबोध्यमानः व्यापारः अप्रधानः, तद्निरूपितकर्मत्वशक्तिः या ग्रामे वर्तते सा अनुक्ता एव, परन्तु तदनुसारेण अत्र द्वितीया प्रवृत्तौ न किञ्चित् बाधकं, यतोहि प्रधानक्रिया अपि तद्वृत्तिकर्मत्वशक्तिः अनुक्तैव इति कारणात्। अतः एवं रीत्या चत्वारि उदाहरणानि अत्र वर्तन्ते। तत्र अभिहिते तु प्रथमा, अनभिहिते इत्यादिकं सर्वं ज्ञात्वा एतदवगन्तव्यं कथं कुत्र का विभक्तिः स्यात् इति। इत्युक्त्वा अल्पम् उक्त्वा मदीयं वाग्व्यापारम् अत्र वाग्व्यापारात् विरमामि। धन्यवादाः महोदय, धन्यवादाः। अधुना विभागीयः पुरुषोत्तमः सन्नद्धः वर्तते। जी नमस्ते भाई। वस्तुतः अत्र यस्य शास्त्रस्य चर्चा संस्कृतसप्ताहस्य आदिमदिने प्रथमदिने भवति, तस्य शास्त्रस्य उत्पत्तिर्कदा अभूत् इति विषये किञ्चित् चर्चां करिष्यामः। भाषायाः उत्पत्तिः कथं भवति इत्यस्मिन् सन्दर्भे विभिन्नाः ध्वनयः भवन्ति। प्राकृतिकाः ध्वनयः यथा तडितध्वनिः,
मेघध्वनिः